प्रणाम्य शिरसा देवं गौरीपुत्रं विनायकम् अक्तवासं स्मरे नित्यम् आयुक्कामार्थसिद्धये प्रथमं एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं यजवक्रं चतुर्तकम् लम्बोदरं पञ्चसृष्टम् च सप्तमं विघ्नराजञ्चवर्णम् तदाष्टमं नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि विसंयपटे नरः न च विघ्नभयं तस्या सिद्धिकरं परम् लभते विद्यां धनार्ति लभते धनम् प्रार्थिलभते त्रान् गतिम्, गतिं वेद्गणपतिस्तोत्रम् भीर्मात्मै फलं लभेत् त्सरेण सिद्धिं च लभते नात्र संशयः कश्चभ्यो ब्राह्मणेभ्यश्च इत्वा यः समर्पयेत् तस्य विद्या भवेत्सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे कृष्णनार्चनन्नामस्त्रीगणेशस्तोत्रम् सम्पूर्णम्